व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अन्यः साम्प्रतं तृतीयाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। अद्य अनद्यतने लङ् इति सूत्रस्य व्याख्यानं भवति। इतः पूर्वं लुङ् इति सूत्रस्य व्याख्यानं जातमासीत्। यतोहि यथा भवन्तः जानन्ति अत्र लुङ् लकारः सामान्यभूते भवति एवं लृट् लकारः सामान्य भविष्यति भवति। एतस्मिन् विषये तत्र अपवादोत्सर्ग विषये तत्र चिन्तनम् आसीत्। तस्मिन् विषये तत्र भिन्न विषयतया अवादत्वाभावः इत्यादि रूपेण तत्र प्रतिपादितम् आसीत्। तस्य विषये ह्यस्तने व्याख्यानं जातम्। अद्य अनद्यतने लङ् इति सूत्रमस्ति। अनद्यतने लङ् इति विषये काशिकाकारः कथयति भूते इत्येव, अर्थात् भूते इत्यस्मात् सूत्रात् अधिकारसूत्रात् भूते इत्यनुवर्तते। एवं अनद्यतने इति अत्र बहुव्रीहि निर्देशः। अविद्यमानाद्यतने भूते अर्थे वर्तमानात् धातोः लङ् प्रत्ययो भवति। अविद्यमानम् अद्यतनं यस्मिन् तत् अनद्यतनम् इति अत्र बहुव्रीहि समासः भवति, बहुव्रीहि निर्देशः अत्र वर्तते। अतः एवं अत्र यदि बहुव्रीहि निर्देशः तर्हि एवं सति अद्यतने प्राप्नोति, न हि अद्यतने अनद्यतनो विद्यते। अद्यतने मुहूर्तादिः अत्र अद्यतनः विद्यते। मुहूर्तादौ अपि क्षणादिः कथं व्यपदेशोद्भावेन यथा मुख्ये भेदे आधाराधेयभावः भवति तटे तिष्ठति, तथा इहापि समुदायवयव आश्रयेण समुदाये अद्यतने अवयवाः अद्यतनाः सन्ति इति तत्र अनद्यतनः न भवति इत्युच्यते। अतः न तु तत्त्वतः अव्यतिरिक्तः अत्र समुदायः आधारः अस्ति। अतएव अत्र भर्तृहरिः तस्मिन् विषये प्रतिपादयति। कालस्यापि अपरं कालं निर्दिशन्त्येव लौकिकाः न च निर्देशमात्रेण व्यतिरेकः अनुगम्यते इति तत्र समाहितम्। अनेन ज्ञायते यत्र अत्र अविद्यमानम् अद्यतनं यस्मिन् कस्मिंश्चित् तत्र अद्यतनं विद्यमानं नास्ति। अयं भूतः कालः तत्र अनद्यतनकालः वर्तते। अतः अनद्यतन इति बहुव्रीहि निर्देशः इति काशिकाकारेण प्रतिपादितम्। अतएव अविद्यमानाद्यतने भूते, तो अविद्यमानम् अद्यतनं यस्मिन् एवं भूतः कः भूतकालः। अतएव अत्र यदि भूते इत्यस्य अनुवृत्तिर्भवति, तो अविद्यमाने अद्यतने भूते अर्थे वर्तमानात् धातोः लङ् प्रत्ययः भवति। अतएव अत्र अकरोत् अहरत् इत्यादि उदाहरणानि अत्र दत्तानि काशिकाकारेण। बहुव्रीहिनिर्देशः किमर्थः इति प्रश्ने अद्य ह्यः वा अभुक्ष्महि व्यामिश्रेमाभूत्, तो अद्य ह्यः वा अभुक्ष्महि। अत्र
अद्य इति कथनेन सामान्यभूतकालः, यः इति कथनेन अनद्यतनभूतकालः विवक्षितः भवति। अतः अत्र व्यामिश्रः अर्थः वर्तते, अर्थात् निश्चितः अनद्यतनकालः अत्र न दीयते इति कृत्वा अत्र अभुक्ष्मैः एवं रूपेण अत्र वाक्यविशेषे अत्र लुङ्लकारः स्यात्, अत्र लङ्लकारः न भवितुमर्हति इति कथनस्य आशयः। परोक्षे च लोकविज्ञाते प्रयोक्तुः दर्शनविषये लङ् वक्तव्यः इति वार्तिकमस्ति। अत्र काशिककारः एतद् वार्तिकम् अत्र प्रस्तौति। एतद् वार्तिकं भाष्ये अपि सम्यक्तया व्याख्यातं भविष्यति। अधुना केवलं सामान्येन एतस्य विवेचनं क्रियते। परोक्षे च लोकविज्ञाते, यत्र लोकविज्ञाते परोक्षे प्रयोक्तुः दर्शनविषये, तत्र प्रयोक्तुः तत्र तत्कार्यं दृष्टं स्यात्, प्रयोक्तुः दर्शनविषये लङ् लकारः भवति। एतस्य कथनस्य आशयः अयमेव, परोक्षे च लोकविज्ञाते प्रयोक्तुः दर्शनविषये। परोक्षे भवति लोकविज्ञातं भवति तत्कार्यं, प्रयोक्तुः दर्शनविषये, प्रयोक्तः तत्र तत्कार्यं दृष्टवान् इत्यर्थः। अर्थात् अब तत्र परोक्षभूतानद्यतन विषये तत्र लङ् न भवति, तो परोक्षे लोकविज्ञाते प्रयोक्तुः दर्शन विषये एव तत्र लङ् भवति। यतो हि परोक्षे अनद्यतनभूते तत्र लिट् लकारस्य प्रयोगः भवति इति कृत्वा एतद्वार्तिकं तत्र परोक्षानद्यतनभूतं वारणाय एतद्वार्तिकम् अत्र प्रदत्तं वर्तते। अरुणद्यवनः साकेतम्, अरुणद्यवनः साकेतम् इत्यत्र तथैव वर्तते। अत्र प्रयोक्तुः दृष्टं दर्शन विषये अत्र वर्तते, अथ च परोक्ष भवति। एवं अरुणद्यवनः माध्यमिकानाम् अत्र तथैव अतएव अरुणत् इति प्रयोगः अत्र लङ् लकारस्य अत्र प्रदत्तः काशिकाकारेण। अस्तु, तावत् भाष्ये कीदृशं व्याख्यानम् एतस्य सूत्रस्य वर्तते तद्वयं पश्यामः। अनद्यतन इति बहुव्रीहिनिर्देशः अद्य ह्यः अभुक्ष्मैः इति भाष्यकारस्य एव इयं पङ्क्तिः पूर्वं तत्र काशिकाकारेण व्याख्याता वर्तते। भाष्यकारः एतत् वार्तिकं व्याचक्षाणः कथयति अनद्यतन इति बहुव्रीहिनिर्देशः कर्तव्यः। अविद्यमानाद्यतनः अनद्यतनः, अविद्यमानाद्यतनः अनद्यतनः, अविद्यमानाद्यतनः इत्यर्थः अविद्यमानः अद्यतनः यस्मिन् इति अनद्यतनः कालः। प्रश्नः भवति, अत्र बहुव्रीहि समासस्वीकारस्य का आवश्यकता? न अद्यतनः इति अनद्यतनः, अद्य भवः अद्यतनः, न अद्यतनः इति अनद्यतनः, अनेनैव कार्यं स्यात्। किमर्थम् अत्र बहुव्रीहिनिर्देशः क्रियते इति प्रश्नः। तो अद्य ह्यः अभुक्ष्मैः इति अयं प्रयोगः काशिका समागतः। अत्र अद्य इति कथनेन अनद्यतनं बाध्यते, अनद्यतनः बाध्यते, यः इति कथनेन अद्यतनः बाध्यते। अतः अत्र निश्चितः नास्ति अद्य वा सः भुक्तवान् ह्यः वा भुक्तवान्। अतः अत्र अनद्यतनस्य कालस्य अनिर्णयात् अत्र सामान्येन लुङ्लकारः एव भवति, लङ्लकारः न भवति इति कथनस्य आशयः। अत्र बहुव्रीहि प्रयोगः अत्र न स्यात्, तर्हि अद्य ह्यः वा अभुक्ष्मैः इत्यत्रापि स्यात्। कथं स्यात् तत्र तत् विषये अत्र यत्र आद्यक्षणं यत्र वर्तते अनद्यतनस्य, तो अनद्यतनस्य आद्यक्षणं तदपि अद्यतनं भवति इति कथनस्य आशयः। तत् सामीप्यात् इति कृत्वा तादृशं समाधानं यत्पूर्वम् अस्माभिः तत्र हरिदत्तग्रन्थदृष्ट्या प्रतिपादितमासीत् तद्रीत्या अत्र बोध्यम्। अतएव अत्र बहुव्रीहि समासः अत्र स्वीक्रियते। अत्र च हि अत्र च अद्य च ह्यश्च अभुक्ष्मैः इति व्यामिश्रे लुङ्गेव यथा स्यात्। भाष्यकारः अपि तथैव कथयति, अद्य च ह्यश्च अभुक्ष्मैः इति व्यामिश्रे, व्यामिश्रे अर्थात् यत्र स्वरूपं निश्चितं नास्ति, अद्य वा भुक्तवान् ह्यस्तने वा भुक्तवान् इति कृत्वा
अत्र अत्र यत्र अनद्यतनं सम्यक्तया विवक्षितं भवति तत्रैव लङ्लकारस्य प्रयोगः। अत्र तथा नास्ति, अतः अत्र लुङ्लकारस्य प्रयोगः भवति इति भाष्यकारः अतएव कथयति व्यामिश्रे लुङ्गेव यथा स्यात्। व्यामिश्रे अर्थात् अनिश्चिते, अनद्यतनस्य अनिश्चिते काले एवं रूपेण भाष्यकारः एतस्मिन् विषये कथयति। अत्र उद्योतकारः, अत्र किं नाम तत्र कैयटग्रन्थः नास्ति, उद्योतकारः अत्र नागेशः कथयति अनद्यतन इति यदि तत्पुरुषः पर्युदाशश्च, अनद्यतनः इति तत्पुरुषः स्यात्, न अद्यतनः इत्यतनः, तत्रापि पर्युदाशः अर्थात् तत्र यदि चेत् तत्र तत्पुरुषः तदापि तत्र किं नाम तत्र प्रसज्यप्रतिषेधः अर्थान्नयः स्यात्, तर्हि तत्र अद्यतने न भवति, ऊते लङ् भवति, अद्यतने न भवति इति कृत्वा सर्वथा अद्यतनस्य निषेधः स्यात्। किन्तु अत्र किं भवति, पर्युदाशे गृहीते सति तत्र पर्युदाशः सदृशग्रह इति कृत्वा अद्यतनभिन्ने भवति, तर्हि आदिक्षणमपि अद्यतनभिन्नं स्यात् इति कृत्वा तत्रापि अनद्यतनं स्यात्, फलतः तत्रापि कार्यं भवतु आदिक्षणे तत्र अद्यतनमेव स्यात्, तथा अद्यतनभिन्नत्वं तत्र न स्यात्। एवं तत्र व्यामिश्रे कालेपि तथा भवितुमर्हति इति कृत्वा तत्र बहुव्रीहिसमासः स्वीक्रियते इति कथनस्य आशयः। अतएव तत्र काशिका उद्योतकारः कथयति प्रसज्यप्रतिषेधे असमर्थ समासः तत्र चेत् प्रसज्यप्रतिषेधः स्वीक्रियेत, तर्हि तत्र समर्थाभावत्र समासाभावः, सामर्थ्यात् तत्र समास परिकल्पना क्रियते, तदेव दोषः। अतएव असमर्थ समास भूत सामान्य च स्यात्, भूत सामान्य च स्यात्, तो अतएव बहुव्रीहि निर्देशः इत्युच्यते। तथा च अविद्यमानाद्यतन भूतकालार्थ वृत्तेः धातोः लङ् इत्यर्थः भवति, अविद्यमानाद्यतन भूतकालार्थ, अतएव अत्र तथा प्रयोगः एतस्य संजातः। अग्रे तत्र काशिका तत्र भाष्यकारः अत्र आक्षिपति यद्येवम् अद्यतनेऽपि लङ् प्राप्नोति न हि अद्यतने अद्यतनः विद्यते। एवमपि अद्यतनेऽपि लङ् लकारस्य प्राप्तिः स्यात्। कथम्? न हि अद्यतने अद्यतनः विद्यते, तो अद्यतनेऽपि अद्यतनः नास्ति इति कृत्वा अद्यतनेऽपि तत्र लङ् लकारस्य प्राप्तिः स्यात्। अत्र प्रश्नः भवति अद्यतनेऽपि हि अद्यतनः विद्यते कथम्? अद्यतनकालेऽपि अद्यतनः विद्यते, अद्यतनेऽपि हि अद्यतनः विद्यते कथम्? व्यपदेशवद्भावेन, व्यपदेशवद्भावेन तत्र अनद्यतने अद्यतने न हि अद्यतने अद्यतनो विद्यते इति प्रश्नः। अद्यतने अद्यतनः न भवति, किन्तु अत्र भाष्यकारः तत्र आक्षेपस्य बाधकं कथयति अद्यतनेऽपि अद्यतनो विद्यते कथं? व्यपदेशिवद्भावेन, व्यपदेशवद्भावेन कथं भवति इति विषये तत्र कैयटः सम्यक् प्रतिपादयति। कैयट ग्रन्थः अत्र अवलोकनीयः। यथा मुख्ये भेदः आधाराधेयभावः भवति, मुख्ये भेदे यत्र मुख्ये भेदे आधाराधेयः, यथा घटे तत्र भूतले घटः, अत्र भूतलं भिन्नं घटः भिन्नः, तो भूतले घटः इत्यत्र आधारधेयः भवति। एवं यथा तटे तिष्ठति देवदत्तः, अत्र तटं तत्र आधारः, देवदत्तादिः तत्र आधेयः, अत्र आधारधेयः सम्भवति। तथा अत्रापि समुदायवयवभेदाश्रयणेन, तो समुदायस्य यदा तत्र उद्भूतभेदाविवक्षा भवति, यतो हि समुदाय तत्र अनुद्भूतभेदविवक्षा, तत्र उद्भूतभेदविवक्षा, तो उद्भूतभेदविवक्षायां
अत्र किं भवति समुदाय अवयव भेद विवक्षायां समुदाय अद्यतने अवयवाः अद्यतनाः सन्ति। समुदाये अद्यतने ये अवयवाः सन्ति ते भी अनद्यतनाः सन्ति इति अनद्यतनः न भवति। अनद्यतनः न भवति सः न तु तत्त्वतः अवयव व्यतिरिक्तः अत्र समुदायः आधारस्तु, किन्तु तत्त्वतः सः समुदायः अवयवव्यतिरिक्तः अत्र समुदायः आधारः न भवितुमर्हति। तत्र एवं तत्र उक्तं वर्तते। अत एव अत्र भर्तृहरि अपि कथयति कालस्यापि अपरं कालं निर्दिशन्ति एव लौकिकाः कालस्य अपरं कालं कालस्य अपरं कालं निर्दिशन्ति एव न च निर्देशमात्रेण व्यतिरेकः नाम अभावः न अनुगम्यते इति अत्र स्वीकृते। अतः अत्र समुदायः यः वर्तते सः समुदायः अवयवरूपः सोऽपि अद्यतनः भवति न भवति अनद्यतनः इति कृत्वा अनद्यतनेपि अद्यतनत्वं स्यात् इति कृत्वा अत्र बहुव्रीहि आश्रीयते इति प्रतिपादितवान् भाष्यकारः। अग्रे तत्र वार्तिककारः कथयति परोक्षे च लोकविज्ञाते प्रयोक्तुर्दर्शन विषये। एतद् वार्तिकं काशिकाग्रन्थे आगतमासीत्। अत्र यतोहि भाष्यानुसारि व्याख्यानं भवति काशिकाकारस्य इति कृत्वा प्रायः समेऽपि वार्तिकविशेषाः तत्र उल्लिखिताः भवन्ति। परोक्षे च लोकविज्ञाते प्रयोक्तुर्दर्शन विषये परोक्षे च लोकविज्ञाते प्रयोक्तुः दर्शन विषये लङ् वक्तव्यः इति एतस्य व्याख्यानं कृतवान् भाष्यकारः। लोकविज्ञाते प्रयोक्ष यत्र यः परोक्षः लोकविज्ञातः भवति प्रयोक्तुः दर्शन विषयश्च भवति तस्मिन् परोक्षे च लोकविज्ञाते प्रयोक्तुः दर्शन विषये लङ् लकारः कथनीयः। यथा अस्माभिः पूर्वम् एतस्य व्याख्याने काशिकाग्रन्थविषये कथितमासीत् परोक्षे लोके अविज्ञाते प्रयोक्तुः अदर्शन विषये तत्र लिट् लकारः कथितः भवति। परोक्षे अनद्यतने परोक्षे अनद्यतन भूते वर्तमानात् धातोः तत्र लिट् लकारः भवति। किन्तु अत्र परोक्षे हि लोकविज्ञाते प्रयोक्तुः दर्शन विषये प्रयोक्तुः अदर्शन विषयः नास्ति प्रयोक्तुः दर्शन विषयः भवति। अतः परोक्षत्वेपि अत्र अनद्यतन परोक्षे तथा नास्ति। परोक्षे नाम तत्र पश्चात् एवं तत्र लङ् लकारः कथनीयः भवति। यथा यवनः साकेतम् अरुणत् यवनः माध्यमिकाम् अरुणत्। अत्र यद्यपि अत्र भूतकालः विवर्तते परोक्षः विवर्तते। अस्माकं समक्षं यवनः साकेतं न अरुणत् एवं मध्यमा न अरुणत् अतः परोक्षं वर्तते। किन्तु लोकविज्ञातमपि वर्तते प्रयोक्तुः दर्शन यः तत्र एतद् वाक्यं प्रयुक्तवान् सः तस्मिन् समये आसीत् स च दृष्टवान् इति कृतः प्रयोक्तुः दर्शन विषयः। अतः अत्र परोक्षे भूतेपि तत्र प्रयोक्तुः दर्शनस्य अविषयः नास्ति इति एतस्मिन् विषयेपि लङ् लकारः भवति इति प्रतिपाद्यति तत्र वार्तिककारः भगवान् भाष्यकारश्च। अत्र प्रश्नः भवति परोक्षे च लोकविज्ञाते प्रयोक्तुः दर्शन विषये इति अत्र परोक्षे इति कथं दत्तं वर्तते। ततो इति विषये अत्र कथयति उदगात् आदित्यः। अत्र आदित्यः उदगात् अर्थात् आदित्यः प्रतिदिनम् उदेति। तो पूर्वदिने उदगात् तत्र यथा कश्चन तत्र प्रातः काले यथा सूर्योदयः सञ्जातः तदनन्तरं कश्चन तत्र भवने स्वपिति सः तत्र भवने तस्मिन् भवने तत्र मन्ये तत्र किञ्चित् तमः भवति इति कृत्वा सः पृच्छति किम् आदित्यः उदगात् अतः सः उत्तरति तथैव आम् आदित्यः उदगात् इति। तो अत्र लुङ् लकारस्य प्रयोगः वर्तते लङ् लकारस्य प्रयोगः नास्ति। अत एव चेत् अत्र परोक्ष इति कथनं न स्यात् तर्हि अत्र उदैत् आदित्यः इति प्रयोगः उदगात् आदित्यः इति प्रयोगः न स्यात्। लोकविज्ञाते इति किमर्थं चकारकठं देवदत्तः
तो देवदत्तः कटं चकार इति सर्वे नैव जानन्ति, किन्तु यवनः साकेतम् अरुण इति सर्वे जानन्ति इति कृत्वा अत्र लोकविज्ञाते। यतो हि देवदत्तः एव जानाति अहं कटं कृतवान् न वा कृतवान्, अथवा तस्य ये गृहे वसन्ति तस्य ये सम्बन्धिनः ते जानन्तु नाम, किन्तु सर्वे तथा न जानन्ति। किन्तु अत्र इयं या घटना यत् यवनः साकेतम् अरुणत्, तो सा तत्र लोकविज्ञाता एषा घटना वर्तते इति कृत्वा सः प्रयोगः तत्र लोकविज्ञातः वर्तते इति कृत्वा अत्र लोकविज्ञातः कथितं वर्तते। प्रयोक्तुः दर्शनविषये इति किमर्थं? प्रयोक्तः तत्र दृष्टवान्, यथा जघान कंसं किल वासुदेवः, वासुदेवः कंसं जघान, तो अत्र यः प्रयोक्तः वर्तते कथाकर्ता वर्तते, तो कथाकर्ता तत्र कथावाचकः अत्र स न जानाति, तस्य समक्षं तत्र कंसं वासुदेवः नैव जघान, वासुदेवः यतो बहु पूर्वं जगान, स तु केवलं तत्र वक्ति अर्थात् तां कथां श्रावयति इति कृत्वा तत्र तथा अर्थः। कंसवधा हि नेदानीन्तन प्रयोक्तुः दर्शनयोग्यः अस्ति, अरुणितितारणे तु तुल्यकालः प्रोक्ता इति वक्तुं शक्यते। यतो हि अत्र साकेतं यवनः अरुणत् इति विषये यः प्रयुक्तः अत्र भाष्यकारः, तस्मिन् समये इयं घटना आसीत् इति कृत्वा अत्र प्रयोक्तुः दर्शन विषयः अयं विषयः भवति इति कृत्वा तत्र अलङ्कारः जायते। तो इत्थं तत्र भाष्यकारः एतत् सूत्रं व्याख्यातवान्। अनेन विज्ञातं भवति एवं भूतः यः भूतकालः सः सर्वथा अनद्यतनः भवति, अपरोक्षः परोक्षो वा भवतु नाम फलतः तत्र विद्यमानात् धातोः लङ्लकारस्य प्रयोगः भवति इति अनेन आयातम्। विभाषा साकाङ्क्षे इति अपरं सूत्रं वर्तते। विभाषा साकाङ्क्षे इति सूत्रविषये अत्र प्रतिपादयति काशिकाकारः। अत्र यतो हि इतः पूर्वं यत् सूत्रं वर्तते यत्र भाष्यग्रन्थः नास्ति तत् सूत्रमस्ति न यदि, अर्थात यत् इति शब्दसहिते अभिज्ञावचनस्य उपपदे लिट् प्रत्ययः न भवति। इतः पूर्वं यतो हि तत्र अस्माभिः यत् सूत्रं पूर्वं पठितमासीत् अन्यद्यत्रे लङ् इत्यस्य अभिज्ञावचने लिट् अनन्तरं न यदि इति वर्तते। विभाषा शाकाङ्क्षे इत्यपि सूत्रम् अत्र लिट् लिकारस्य विधानं करोति। अतएव अत्र उच्यते यत् यदि इत्यस्य अत्र अनुवर्तनं न भवति। विभाषाकाङ्क्षे इति सूत्रे यदि इति न अनुवर्तते, अतः अत्र उभयत्र विभाषा, उभयत्र विभाषा इत्यर्थः अत्र प्राप्त विभाषा अप्राप्त विभाषा। प्राप्तौ सत्यां विभाषा इति प्राप्त विभाषा, अप्राप्तौ सत्यां विभाषा इति अप्राप्त विभाषा। उभयत्र विभाषा। अभिज्ञावचने उपपदे यत् शब्द सहिते केवले च, यत् शब्द सहिते केवले च विभाषा लृट् प्रत्ययः भवति। यतो हि अत्र किम् अस्ति, अभिज्ञावचने उपपदे अत्र लृट् लकारस्य प्राप्तिः अभिज्ञावचने लृट् इति सूत्रेण वर्तते। यत् शब्द सहिते अभिज्ञावचने उपपदे तत्र न यदि इति सूत्रेण तस्य निषेधः वर्तते। एतत् सूत्रं किं कथयति, न यदि इति सूत्रस्य यत्र निषेधः तत्र प्राप्तिर्नास्ति तस्मिन् विषयेऽपि तत्र विभाषया लिट् लकारस्य प्रयोगः भवति। साकाङ्क्षश्चेत् प्रयोक्ता, किन्तु प्रयोक्ता तत्र साकाङ्क्षा स्यात्। लक्ष्यलक्ष्ययोः सम्बन्धे प्रयोक्तुः आकाङ्क्षा भवति। लक्ष्यलक्ष्ययोः सम्बन्धे, लक्ष्यलक्ष्ययोः यः सम्बन्धः तस्मिन् सम्बन्धे प्रयोक्तुः यः वाक्य प्रयोक्ता वर्तते तस्य आकाङ्क्षा स्यात्। अभिजानासि देवदत्त कश्मीरेषु वत्स्यामः तत्र ओदनं भोक्ष्यामहे। अत्र अभिजानासि इत्यत्र अभिज्ञावचनम् अत्र वर्तते। कश्मीरेषु वत्स्यामः तत्र ओदनं भोक्ष्यामहे। एवं एतस्मिन् विषये
अत्र अभिजानासि इति देवदत्त कश्मीरी श्रुत अभिजानासि इति अभिज्ञावचन विषये अत्र वस धातोः अत्र लृट् लकारे कृते सति वत्स्यामः इति रूपं वर्तते। तत्रैव प्रयोक्तुः आकांक्षा वर्तते, यतोहि तत्र ओदन भक्षणस्य आकांक्षा वर्तते इति कृत्वा अत्र ओदनं भोक्ष्यामहे इत्यत्रापि अत्र लृट् लकारस्य प्रयोगः भवति। अभिजानासि देवदत्त मगधेषु वत्स्यामः तत्र ओदनं भोक्ष्यामहे इत्यापि तत्रैव बोध्यते। यदि खल्वपि अभिजानासि देव यत् कश्मीरेषु वत्स्यामः अत्र यत् प्रयोगः वर्तते। तो पूर्व प्रयोगे अभिजानासि देव कश्मीरो स तत्र भोक्ष्यामहे इत्यत्र विज्ञावचने लृट् इति सूत्रे लृट् लकारस्य प्राप्तिः। एतत् सूत्रं विकल्पेन तत्र कार्यं करोति, अर्थात् लृट् लकारस्य प्रयोगं करोति। एवं अभिजानासि देव यत् कश्मीरस्य अत्र यत् प्रयोगः वर्तते। न यदि इति सूत्रेण यद्यपि निषेधः अस्ति, तथापि अत्र यत् शब्दप्रयोगे अत्र अप्राप्तविभाषा वर्तते, अप्राप्तस्य विभाषा इति कृत्वा अत्र वत्स्यामः भोक्ष्यामः इति रूपं निष्पद्यते। अभिजानासि देव यत् कश्मीरेषु अवसाम यत् तत्र ओदनम् अभुक्ष्महि। एवं अत्र लुङ् लकार तत्र लृट् लकारस्य प्रयोगाभावात् अत्र किं नाम अत्र लङ् लकारस्य प्रयोगः भवति। तो वासः लक्षणं भोजनं लक्ष्यम्। अत्र वासः लक्षणं वर्तते, भोजनं तत्र लक्ष्यं वर्तते। अर्थात् तत्र अस्माकं वासः भोजनार्थं वर्तते। तो लक्ष्यम् अस्ति तत्र भोजनं, वासः वर्तते तत्र लक्षणम्। एवं एतस्य विचारः अत्र काशिकाग्रन्थे एतत् सूत्रस्य वर्तते। भाष्यकारः अपि तथैव अत्र प्रतिपाद्यते, या एवं वक्तुं शक्यते भाष्यकारः यथा प्रतिपादितवान् तथैव काशिककारेण प्रतिपादितम् इति कृत्वा भाष्यग्रन्थोऽपि यद्यपि सामान्यरूपेण व्याख्यातो भवति, तथापि साक्षात् भाष्यकारस्य यद् व्याख्यानं तदस्माभिः चिन्तनीयमस्ति इति कृत्वा चिन्त्यते। भाष्यकारः अत्र पृच्छति किमु उदाहरणम्, अर्थात् विभासाकांक्षे इति सूत्रस्य उदाहरणं किं भवितुमर्हति। अभिजानासि देवदत्तो कश्मीरान् गमिष्यामः तत्र सप्तोन् पास्यामः। अत्र अभिजानासि इत्यत्र अभिज्ञावचन इति प्रयोगः वर्तते। फलतः अत्र कश्मीरान् गमिष्यामः अत्र गम धातोः लृट् लकारे सति अनेन सूत्रेण गमिष्यामः। एवं पा धातोः लृट् लकारे सति पास्यामः इति रूपं भवति। एवं तत्र अभावे यतोहि पक्ष इत्यर्थः अभिजानासि देवदत्त कश्मीरान् अगच्छाम लङ् लकारस्य प्रयोगः भवति। तत्र सक्तून् अपीबाम उभयत्र अत्र लङ् लकारस्य प्रयोगः भवति। अगच्छाम पिबाम इति रूपं निष्पद्यते। भवेत् पूर्वं परम् आकांक्षति इति साकांक्षं स्यात्। भवेत् पूर्वं परम् आकांक्षति, पूर्वं परम् आकांक्षति इति साकांक्षं स्यात्। परं तु कथं साकांक्षम्, अर्थात् पूर्वं परम् आकांक्षति तर्हि साकांक्षं भवति। यतो पूर्वशब्दः कस्मात् पूर्वः इति कृत्वा परस्य आकांक्षा भवति। किन्तु परं कथं परं परशब्दः कथं साकांक्षं स्यात्, परं कथं साकांक्षं स्यात् इति आक्षेपः भवति। इति विषयेपि अत्र प्रदीपकारः किञ्चित् विचारेण कथयति। यत् अति प्रसिद्धं वासगमनादि तल्लक्षणं, यत् अति प्रसिद्धं वासगमनादि तल्लक्षणं भवति। तच्च परार्थम उपादीयमानं यत् तत् स्मार्यमाणत्वात् तल्लक्ष्यं भोजनादि प्रति भवतु साकांक्षम्। लक्ष्यं तु प्रधानम् अपकरोपकारी, लक्ष्यं यद् वर्तते तत् प्रधानस्य प्रधानम् अपरोपकारी, अपरोपकारित्वात् कथं तत् साकांक्षं स्यात् इति प्रश्नः। एतस्मिन् विषये तत्र नागेषु तथैव कथयति। यत् परबोधनार्थम् उपादीयते तदेव लक्षणं भवति। यत्तत् स्वार्यमाणत्वात् तल्लक्ष्यं भोजनादि तत्प्रति भवतु लक्षणं साकांक्षम् इत्यन्वयः।
यद्य पुरुषगत आकांक्षाया एव अर्थानां साकांक्षत्व व्यवहारः आकांक्षायाः चेतन धर्मत्वात्। यदि आकांक्षा चेतनेषु एव भवति अचेतनेषु न भवति तथापि तस्यापि गमनेन सक्तुपानं बोधयिष्यामि इत्येव आकांक्षा। तस्यापि तत्र आकांक्षा भवति किमेन गमनेन तत्र सक्तुपानं बोधयिष्यामि इति आकांक्षा तस्य अतएव न विपरीता इति भाव इति वक्तुं शक्यते। अतएव भाष्यकारः समाधाति परमपि साकांक्षं भवति कथम् अस्ति अस्मिन् आकांक्षा इत्यतः साकांक्षम् अत्रापि तत्र आकांक्षा इत्यतः एव साकांक्षत्वम् अत्र दर्श्यते इति विषये अत्र भाष्यकारः प्रतिपादनं कथयति। विभाषा साकांक्षे सर्वत्र अत्र विभाषाकांक्षे सर्वत्र इति वक्तव्यम् अर्थात् सर्वत्र तथा भवति। क्व सर्वत्र उच्यते यदि च अयदि च यदि इत्यस्य प्रयोगै भवति यदि इत्यस्य अप्रयोगै भवति। यथा अत्र यदि इत्यस्य प्रयोग विषये अभिजानासि देवस्य यत् कश्मीरान् गमिष्यामः यत् कश्मीरान् अगच्छामः अत्र वैकल्पिकी प्रवृत्ति एवं यत् तत्र ओदनं भोक्ष्यामहे यत् तत्र ओदनम् अभुक्ष्महि इत्ये प्रयोगद्वयं भवति। अयदि विषये अभिजानासि देवदत्त कश्मीरान् गमिष्यामः कश्मीरान् आगच्छामः इत्यापि इत्यत्रापि तत्र ओदनं भोक्ष्यामहे तत्र ओदनम् अभुङ्क्ष्महि अत्रापि भवति। तो एवं रीत्या अत्र यथा पूर्वम् उक्तम् आसीत् काशिका ग्रन्थे अत्र या विभाषा वर्तते सा प्राप्त विभाषा अप्राप्त विभाषा। प्राप्त विभाषा भवति तत्र यत्र यदि इत्यस्य प्रयोगः नास्ति अर्थात् पाश्चात् यत् प्रयोगः अर्थात् विजानासि देवदत्त कश्मीरान् गमिष्यामः कश्मीरान् अगच्छामः एव रूपेण अत्र विभाषा वर्तते। अत्र तु तत्र प्राप्त विभाषा वर्तते। अभिज्ञावचने लिट् इति सूत्रेण प्राप्तम् आसीत् नित्यं प्राप्तम् आसीत् लिट् लकारस्य प्रयोगः आकांक्षितम् आसीत् किन्तु अत्र वैकल्पिकः स भवति अनेन सूत्रेण। एवमेव यदि इत्यस्य प्रयोगे अत्र केनापि सूत्रेण लङ्लकारस्य प्राप्तः न लङ् तत्र न यदि सूत्रेण लङ्लकारः तत्र निषिद्धः भवति इति कृत्वा अनेन सूत्रेण अत्र वैकल्पिकी प्रवृत्तिर्भवति। तेन अभिजानासि देवदत्त कश्मीरान् गमिष्यामः कश्मीरान् आगच्छामः इति रूपेण अत्र वक्तुं शक्यते। अग्रे तावत् अत्र तस्य विषये सूत्रं वर्तते। एतत् सूत्रं तु एतावदेव अत्र व्याख्यातमस्ति। अग्रे सूत्रं वर्तते परोक्षे लिट्। परोक्षे लिट् इति सूत्रम् अतीव महत्त्वपूर्णं सूत्रं वर्तते। एतस्य व्याख्यानविषये अत्र काशिकाकारः कथयति भूतान्यद्यतने इति वर्तते। अर्थात् भूते इति अधिकारसूत्र भूतेस्य तस्य अनुवृत्तिः भवति। अन्यद्यतने लङ् इति सूत्रात् अत्र अन्यद्यतने इत्यस्य अनुवृत्तिर्भवति। तस्य विशेषणम् अत्र परोक्षग्रहणम् अत्र भवति। तेन भूताद्यतन परोक्षेऽर्थे वर्तमानात् धातोर्लिट् प्रत्ययः भवति। अत्र एवं तत्र अद्यतने अपरोक्षे भूते अर्थे वर्तमानः यः धातुः वर्तते। तो एवं तस्मात् धातुः अत्र लिट् प्रत्ययः अर्थात् लिट् लकारः भवति। अत्र प्रश्नः भवति अत्र परोक्षत्वस्य निर्वाहः कथं स्यात्। तत्र काशिकाकारः कथयति ननु च धात्वर्थः सर्वः परोक्षः। यतो हि पूर्वम् अत्र भगवता भाष्यकारेण प्रतिपादितमासीत् यत् क्रिया या वर्तते सा अत्यन्ता परोक्षा वर्तते। तत्र तस्य पिण्डत्वे निदर्शनं न तत्र कर्तुं शक्यते इति उक्तमासीत् भाष्यकारेण। सा कथयति क्रियाणाम् अत्यन्ता
अपर दृष्टा अनुमानगम्या न शक्या पिंडीभूता निदर्शयितुम् इति भाष्यकारः अत्र उक्तवान् क्रिया विषये। तर्हि यदा सर्वापि क्रिया परोक्षाः एव भवन्ति तर्हि अत्र परोक्ष इति कथनस्य किं तात्पर्यम्, अर्थात् परोक्ष इति विशेषणं तत्र व्यर्थमेव भवति। अतएव अत्र काशिकाकारः ननु च धात्वरथः सर्वधात्वरथः नाम क्रिया व्यापारः इत्यर्थः। सर्वः परोक्षः भवति, सर्वो व्यापारः परोक्षः भवति, कुत्रापि प्रत्यक्षतया निर्दिश्यते तत्र सत्यमेव तथा अस्ति। अस्ति च लोके धात्वर्थे नापि कारकेषु प्रत्यक्षाभिमानः, धात्वर्थे नापि कारकेषु प्रत्यक्षाभिमानः वर्तते। अतः कारकमाध्यमेन तस्य परोक्षत्वं विहन्यते इति कथनस्य आशयः स यत्र नास्ति, अर्थात् धात्वर्थे नापि कारकेषु प्रत्यक्षाभिधानं यत्र नास्ति तत्परोक्षम उच्यते। तत्र जहार चकार जहार इति उत्तम विषयेपि चित्त व्यापेक्षा, चित्तस्य व्यापेक्षा अत्र किं भवति, परोक्षता संभवत्ते, परोक्षता अत्र भवति। तद् यथा सुप्तोऽहं किल विललाप, अहं सुप्तावस्थायामपि अतीवतया विलापं कृतवान्, यद्यपि अत्र तथा नास्ति। तत्र परोक्षत्व विषये अत्र किमस्ति, स यत्र नास्ति तत्परोक्षम् इत्युच्यते। तथा अत्र कथं स्यात्, उच्यते उत्तम विषयेपि चित्तव्याक्षेपात्, चित्तस्य चित्रव्याक्षेपः भवति तथा परोक्षता भवति। यथा कश्चन तत्र प्रमत्तः भजायते तदा न तथा विचारशक्तिः तस्मिन् भवति यत् एतत् उचितम् एतत् अनुचितं वा सर्वम् अनुष्ठाति यथा प्रतिदिनं तत्र सर्वमपि अनुतिष्ठाति यथा प्रतिदिनं करोति स्म। उत्तम विषयेपि चित्तव्याक्षेपात् परोक्षता संभवत्येव। तद्यथा सुग्रीवं सुप्तोऽहं किल विललाप इति विषये तत्र चिन्तनं भवति। अत्यन्तान्नवे च लिड् वक्तव्यः, अत्यन्तान्नवे तत्र अत्यन्त अपन्नवः यत्र वर्तते तत्र लिट् लकारः प्रयोग प्रयुज्यते। यथा तत्र प्रयोगः दत्तः वर्तते, नाहं कलिंगान् जगामो दक्षिणापथं प्रविष्टोऽसि, अत्र नाहं दक्षिणपथं प्रविवेश इति तस्य आशयः वर्तते। इत्थं काशिकग्रन्थे एतत् सूत्रं व्याख्यातं भवति। अत्र भाष्यकारः अपि एतस्य सम्यक् व्याख्यानम् अत्र विदधाति। सः कथयति, परोक्ष इत्युच्यते, परोक्ष अत्र भूते तत्र परोक्षे भूते अनद्यतरे वर्तमानात् धातोः लिट् लकारस्य प्रयोगः भवति। सूत्रार्थः निष्पन्नः, यस्य विषये पूर्वं चर्चा जाता। अत्र प्रश्नः भवति, परोक्षे इत्युच्यते किं परोक्षं नाम, परोक्ष इत्यनेन किं गृह्यते इति प्रश्नः। अत्र कैयटः एतस्य प्रश्नस्य विषये तत्र व्याख्यां कुर्वन् कथयति, यद्यपि इन्द्रिय अविषयः अर्थः परोक्ष शब्दवाच्यः, परोक्ष तत्र परोक्षः अर्थात इंद्रियस्य अविषयः, तो यद्यपि इंद्रिय अविषयः अर्थः परोक्ष शब्दवाच्यः इति जानाति इति तत्र ज्ञानं वर्तते, तथापि सर्वस्याः क्रियायाः परोक्षत्वात् विशेषणानार्थक्यम् इति पृच्छति। याः सम्पूर्णाः याः क्रियाः सन्ति तासां समासाम् अत्र परोक्षपूर्वकं तत्र विधानं भवति। तत्र किं करणीयं वर्तते, यत् अत्र परोक्ष शब्दः यः अत्र प्रयुक्तः वर्तते सः सर्वस्याः क्रियायाः परोक्षत्वात् विशेषणानार्थक्यम् इति कृत्वा अत्र प्रश्नः परोक्षे इत्युच्यते। किं परोक्षं नाम, तत्र भाष्यकारः प्रतिपादयति यत् परम अक्षणः परोक्षम्, स्वस्य अक्षणः परोक्षः नास्ति, अपितु परस्य परम अक्षणः परम परोक्षम् इति वर्तते। अत्र मयूरवंशकत्वात् समासः अत्र भवति।
अच प्रत्ययो पूर्व इति सूत्रेण अत्र अच इति योग विभागात् अतएव अत्र निपातनात् समासान्तः अच प्रत्यय तेन परोक्षम इति भवति अथवा प्रतिपरसमनुभ्योक्षणः इति सूत्रेण अत्र समासान्तात् टच प्रत्ययः सच यद्यपि अव्ययीभावे विधीयते परोक्षित शब्द अव्ययीभावे सिद्ध्यते अव्ययीभावे विधीयते तथापि पर शब्दस्य अक्षि शब्देन अव्ययीभावा संभवात् पर शब्दस्य अक्ष शब्देन तत्र अव्ययः समासः न भवतु बर्हति समासाभावात् अत्र किं जायते तो अत्र एवम् अस्ति तो अत्र परशब्दस्य अक्षिशब्देन अव्ययीभावः संभवात् समासान्तरे विज्ञायते समासान्तरं तत्र विज्ञातं भवति वृत्तिविषये च अक्षिशब्दः सर्वेन्द्रियवाची वर्तते न तु चक्षुर्मात्रपर्यायः वर्तते फलतः अन्यथा इंद्रियान्तर विज्ञातं वस्तु परोक्ष शब्दवाच्यं स्यात् अतः अत्र अक्षि शब्दः सर्वेन्द्रियवाची वर्तते किंतु चक्षुमात्रवाची नास्ति अन्यथा इंद्रियान्तर विज्ञातम् अर्थात कर्णेन्द्रिय विज्ञातं तदपि तत्र परोक्षं स्यात् अथवा तत्र घ्राणेन्द्रिय विज्ञातम् अत्र परोक्षं स्यात् तत्परोक्षम् अस्माभिः न भूत् न भवेत् इति कृत्वा एतत् कथनं वर्तते अत्र कैयटः अत्र प्रतिपादन कहते अन्यथा इंद्रियान्तर विज्ञातं वस्तु परोक्ष शब्दं वाच्यं स्यात् अर्थात यत्र अक्षे चक्षुरिन्द्रियेण यस्य प्रत्यक्षं न भवति किन्तु घ्राणेन्द्रिय त्वगिन्द्रियेण वा प्रत्यक्षं भवति तदपि परोक्षं स्यात् तत्रापि तथा प्रयोगं स्यात् अतएव अत्र तथा चिन्तनं क्रियते ननु यत् इन्द्रियात् परम् इन्द्रियागोचरताम् आपन्नं वस्तु तत्परोक्षम् इत्यर्थः इति एतस्मिन् विषये खण्डनं कृतवान् अग्रे अक्षि पूर्वम् अक्षि पुनः किम् अत्र अक्षि इति शब्दः अक्षणः परं परोक्षम् अत्र अक्षि शब्दः पुनः कथं दत्तः वर्तते या अथवा अक्षि शब्दः कथं सिद्ध्यति तो अश्नोतेः अयम् औणादिकः करणसाधनः सि प्रत्ययः अक्षि इत्यत्र अश् धातोः अत्र औणादिकः करणसाधनः अर्थात तत्र करणे अर्थे अत्र सि इति प्रत्ययः भवति अश्नुते अनेन इति अक्षि अश्नुते प्राप्नोति अनेन इति अक्षि इति अत्र अश सि इति भवति अत्र श या वर्तते तस्य जस्त्वात् अत्र जस्त्वे सति अत्र किं नाम तत्र अश इति वर्तते तो अश इत्यत्र ब्रश्य ब्रश्य भ्रज छाम श इति सूत्रेण अत्र श इति भविष्यति षडोकाशि इति क भविष्यति अनन्तरं तत्र ककार पकारः ककारात् परः यः सि घटकः सकारः तस्यापि षत्वे काशान्ते क्ष कृते अक्षि इति रूपं निष्पद्यते एवम् अक्षि इति शब्दः वर्तते यद्येवं परोक्षम् इति प्राप्नोति अत्र अक्षणः परं परोक्षम् इति स्यात् परोक्षम् इति स्यात् यतो अव्ययीभाव समासः तर्हि परोक्षं स्यात् परोक्षे सति अत्र परोक्षे लिट् इति प्रयोगः न भवेत् तो यद्येवं परोक्षम् इति प्राप्नोति उच्यते नैष दोषः परो भावः परस्य अक्षे परोक्षे इति लिट् दृश्यताम् परशब्दस्य अक्षशब्दे उत्तरपदे परः भावः अत्र परशब्दस्य अक्षशब्दे उत्तरपदे अत्र परो भावः भवति अर्थात पर इति परो इति भावः भवति तेन परोक्षम् शब्द निष्पद्यते उत्तम वादेः परा अक्षणः अथवा परशब्दात् उत्तरस्य अक्षि शब्दस्य अत्र उत्तम स्यात् तेन पर अक्षि परोक्षि इत्यत्र एवं भवति अत्र अक्षि घटकः आकारः स तत्र उकारः भवेत् नाम गुणे सति परोक्षमिति रूपं स्यात् इत्यपि समाधानं कश्चिन् वदति उत्तम वा आदेः परात् अक्षणः अत्र अक्षणः
आदेः अत्र भवति। अथवा परशब्दात् उत्तरस्य अक्षशब्दस्य तत्र वक्तव्यं स्यात् एवमपि कथनं शोभनं वर्तते। इत्थम् अग्रे अत्र वार्तिकं वर्तते। सिद्धं वा अस्मात् निपात्रात्। कथं सिद्ध्यति? निपात्रात् अथवा निपात्रात् सिद्धं भवति परोक्षे लिट् इति। निर्विभाग अर्थात् अत्र समासादिकं कार्यं स्वीक्रियते। निपातनात् परोक्षे परोक्ष इति परोक्षः इति शब्दः सिद्ध्यति। निर्भागः समुदाय एव इंद्रिया गोचरार्थवाची अत्र निपातनात् सिद्ध्यति परोक्षे। इत्थम् अत्र समाधानं भाष्यकारेण अत्र कृतं वर्तते। कस्मिन् पुनः परोक्षे लिट् भवति। परोक्षः किं स्यात्? उच्यते कालः। काले परोक्षे लिट् भवति। अत्र यथा कालस्य नित्यपक्षः उपाधिभेदात् भूतादिभ्यव्यपदेशस्त तथा परोक्षत्वमपि तथैव मदीयं वर्तते। तस्य तथा ज्ञानं भवितुमर्हेत्। अत्र एवम् अग्रे तत्र विचारः भवति। न च न वा एकालाधिकारोऽस्ति। अत्र एवम् अस्ति। किं प्रश्नः भवति? न वै कालाधिकारोऽस्ति। अत्र कालस्य अधिकारः नास्ति। एवं तर्हि धातु इति वर्तते। धातौ परोक्षे एवम् अर्थं कुर्मः। धातुर्वै शब्दः। धातुर्वै शब्दः वर्तते। न च शब्दस्य प्रत्यक्ष परोक्षताभ्यां सम्भवति। शब्दस्य परोक्षत्व तत्र अत्र यद्यपि अत्र स्वीकृतं भाष्यकारेण एवं तर्हि धातुः इति वर्तते। धातौ परोक्षे अथवा धातुर्वै शब्दः न शब्दस्य प्रत्यक्ष परोक्षतायां संभवः अस्ति। इत्थं धातुर्वै शब्दः न शब्दस्य प्रत्यक्ष परोक्षतायां संभवः अस्ति। अत्र समाधानं वदति। सब शब्दे संभवात् अर्थे कार्यं विज्ञास्यते। शब्दे असंभवात् अर्थ विषय अत्र कार्यं विज्ञाते। परोक्षे धातौ तत्र परोक्षे धात्वर्थः। परोक्षे धातौ परोक्षे धात्वर्थः। एवम् अत्र समाधानं कथितवान्। एतस्मिन् सूत्रे भूयान् विचारः वर्तते। अतएव अत्र अधुनैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।